ॐ नमो भगवते वासुदेवाय। उद्धव उवाच यत्त्वयाभिहितः पूर्वं धर्मस्त्वद्भक्तिलक्षणः वर्णाश्रमाचारवतां सर्वेषां द्विपदामपि यथानुष्ठीयमानेन त्वयि भक्तिर्नृणां भवेत् स्वधर्मेणारविन्दाक्ष तत्समाख्यातुमर्हसि पुरा किल महाबाहो धर्मं परमकं प्रभो यत्तेन हंसरूपेण ब्रह्मणेभ्यात्थ माधव स इदानीं सुमहता कालेनामित्रकर्षण न प्रायो भवितामर्त्यलोके प्रागनुशासितः वक्ता कर्ता वितानान्यो धर्मस्याच्युत ते भुवि सभायामपि वैरिञ्च्यां यत्र मूर्तिधराः कलाः कर्त्रा वित्रा प्रवक्त्रा च भवता मधुसूदन त्यक्ते महीतले देव विनष्टं कः प्रवक्ष्यति तत्त्वन्नः सर्वधर्मज्ञधर्मस्त्वद्भक्तिलक्षणः यथा यस्य विधीयेत तथा वर्णय मे प्रभो। श्रीशुक उवाच इत्थं स्वभृत्यमुख्येन पृष्टः स भगवान् हरिः प्रीतः क्षेमाय मर्त्यानां धर्मानाः सनातनान्। श्रीभगवानुवाच धर्म्य एष तव प्रश्नो नैश्रेयसकरो नृणां वर्णाश्रमाचारवतान्तमुद्धव निबोध मे। आदौ कृतयुगे वर्णो नृणां हंस इति स्मृतः कृतकृत्याः प्रजाजात्या तस्मात् कृतयुगं विदुः वेदः प्रणव एवाग्रे धर्मोऽहं वृषरूपधृक् उपासते तपोनिष्ठा हंसं मां मुक्तकिल्बिषाः। त्रेतामुखे महाभागप्राणान्मे हृदयात्रये विद्याप्रादुरभूत्तस्य अहमासन् त्रिवृन्मखः विप्रक्षत्रियविट्शूद्रामुखबाहूरुपादजाः वैराजात्पुरुषाज्जाताय आत्माचारलक्षणाः। गृहाश्रमो जघनतो ब्रह्मचर्यं हृदो मम वक्षस्थानाद्वने वासोऽन्यासशीर्षणि संस्थितः वर्णानामाश्रमाणां च जन्मभूम्यनुसारिणीः आसन् प्रकृतयो नृणान्नीचैर्नीचोत्तमोत्तमाः शमोदमस्तपःशौचं सन्तोषः क्षान्तिरार्जवम् मद्भक्तिश्च दया सत्यं ब्रह्म प्रकृतयस्त्विमाः। तेजोबलं धृतिः शौर्यं तितिक्षौदार्यमुद्यमः स्थैर्यं ब्रह्मण्यतैश्वर्यं क्षत्रप्रकृतयस्त्विमाः। आस्तिक्यं दाननिष्ठा च अदम्भो ब्रह्मसेवनम् अतुष्टिरर्थोपचयैर्वैश्यप्रकृतयस्त्विमाः। शुश्रूषणं द्विजगवान् देवानां चाप्यमायया तत्र लब्धेन सन्तोषः शूद्रप्रकृतयस्त्विमाः। अशौचमनृतं स्तेजन्नास्तिक्यं शुष्कविग्रहः कामक्रोधश्च तर्षश्च स्वभावोऽन्ते वसायिनाम्। अहिंसा सत्यमस्तेजमकामक्रोधलोभता भूतप्रियहितेहा च धर्मोऽयं सार्ववर्णिकः द्वितीयं प्राप्यानुपूर्व्यां जन्मोपनयनं द्विजः वसन् गुरुकुले दान्तो ब्रह्माधीयीत चाहुतः मेखलाजिनदण्डाक्षब्रह्मसूत्रकमण्डलोन् जटिलोधौतदद्वासो रक्तपीठः कुशान् दधत् स्नानभोजनहोमेषु जपोच्चारे च वाग्यतः नच्छिन्द्यान्नखरोमाणि कक्षोपस्थगतान्यपि रेतो नावकिरेज्जातु ब्रह्मव्रतधरः स्वयम् अवकीर्णेव गाह्याप्सु यतासु स्त्रिपदीं जपेत् अग्न्यर्काचार्यगोविप्रगुरुवृद्धसुराञ्छुचिः समाहितवुपासीत सन्ध्ये च यतवाग्जपन्
आचार्यं मां विजानीयान्नावमन्येत कर्हिचित् न मर्त्यबुद्ध्या सूयेत सर्वदेवमयो गुरुः सायं प्रातरुपानीय भैक्ष्यं तस्मै निवेदयेत् यच्चान्यदप्यनुज्ञातमुपजुञ्जीत संयतः शुश्रूषमाण आचार्यं सदोपासीत नीचवत् यानशय्यासनस्थानैर्नातिदूरे कृताञ्जलिः एवं वृत्तो गुरुकुले वसेद्भोगविवर्जितः विद्यासमाप्यते यावद्बिभ्रद्व्रतमखण्डितम् यद्यसौ छन्दसां लोकमारोक्ष्यन् ब्रह्मविष्टपम् गुरवे विन्यसेद्देहं स्वाध्यायार्थं बृहद्व्रतः अग्नौ गुरावात्मनि च सर्वभूतेषु मां परम् अपृथग्धीरुपासीत ब्रह्मवर्चस्व्यकल्मषः स्त्रीणान्निरीक्षणस्पर्शसंलापक्ष्वेलनादिकं प्राणिनो मिथुनीभूता न गृहस्थोऽग्रतस्त्यजेत् शौचमाचमनं स्नानं सन्ध्योपासनमार्जवम् तीर्थसेवा जपोस्पृश्या भक्ष्या सम्भाष्यवर्जनम् सर्वाश्रमप्रयुक्तो यन्नियमः कुलनन्दन मद्भावः सर्वभूतेषु मनोवाक्कायसंयमः एवं बृहद्व्रतधरो ब्राह्मणोऽग्निरिवज्ज्वलन् मद्भक्तस्तीव्रतपसा दग्धकर्माशयोमलः अथानन्तरमावेक्ष्यन् यथा जिज्ञासितागमः गुरवे दक्षिणान् दत्त्वा स्नायाद्गुर्वनुमोदितः गृहं वनं वोपविशेत् प्रव्रजेद्वाद्विजोत्तमः आश्रमादाश्रमं गच्छेन्नान्यथा मत्परश्चरेत् गृहार्थी सदृशीं भार्यामुद्वहेदजुगुप्सिताम् यवीयसीन्तु वयसा तां सवर्णामनुक्रमात् इज्याध्ययनदानानि सर्वेषाञ्च द्विजन्मनां प्रतिग्रहोऽध्यापनञ्च ब्राह्मणस्यैव याजनम् प्रतिग्रहं मन्यमानस्तपस्तेजो यशोनुदम् अन्याभ्यामेव जीवेत शिलैर्वादोषदृक्तयोः ब्राह्मणस्य हि देहोऽयं क्षुद्रकामाय नेष्यते कृच्छ्राय तपसे चेह प्रेत्यानन्तसुखाय च शिलोञ्छवृत्त्या परितुष्टचित्तो धर्मं महान्तं विरजञ्जुषाणः मय्यर्पितात्मा गृह एव तिष्ठन्नातिप्रसक्तः समुपैति शान्तिम् समुद्धरन्ति ये विप्रं सीदन्तं मत्परायणं तानुद्धरिष्ये न चिरादापद्भ्यो नौरिवार्णवात् सर्वाः समुद्धरेद्राजापितेव व्यसनात् प्रजाः आत्मानमात्मना धीरो यथा गजपतिर्गजान् एवं विधो नरपतिर्विमानेनार्कवर्चसा विधूयेहाशुभं कृत्स्नमिन्द्रेण सह मोदते सीदन् विप्रो वणिग्वृत्त्या पण्णीरे वापदन्तरेत् खड्गेन वापदाक्रान्तो नश्ववृत्त्या कथञ्चन वैश्यवृत्त्या तु राजन्यो जीवेन्मृगययापदि चरेद्वा विप्ररूपेण नश्ववृत्त्या कथञ्चन शूद्रवृत्तिं भजेद्वैश्यः शूद्रः कारुकटक्रियां कृच्छ्रान्मुक्तो न गर्ह्येण वृत्तिं लिप्सेत कर्मणा वेदाध्यायस्वधा स्वाहा बल्यन्नाद्यैर्यथोदयं देवर्षिपितृभूतानि मद्रूपाण्यन्वहं यजेत यदृच्छयोपपन्नेन शुक्लेनोपार्जितेन वा धनेनापीडयन् भृत्यान्यायेनैवाहरेत् क्रतून् कुटुम्बेषु न सज्जेत न प्रमाद्येत् कुटुम्ब्यपि विपश्चिन्नश्वरं पश्येददृष्टमपि दृष्टवत् पुत्रदाराप्तबन्धूनां सङ्गमः पान्थसङ्गमः अनुदेहं वियन्त्येते स्वप्नो निद्रानुगो यथा इत्थं परिमृशन्मुक्तो गृहेष्वतिथिवद्वसन्
न गृहैरनुबध्येत निर्ममो निरहङ्कृतः कर्मभिर्गृहमेधीयैरिष्ट्वा मामेव भक्तिमान् तिष्ठेद्वनं वोपविशेत् प्रजावान् वा परिव्रजेत् यस्त्वासक्तमतिर्गेहे पुत्रवित्तैषणातुरः स्त्रैणः कृपणधीर्मूढो ममाहमिति बध्यते अहो मे पितरौ वृद्धौ भार्या बालात्मजात्मजाः अनाथा मामृते दीनाः कथं जीवन्ति दुःखिताः एवं गृहाशया क्षिप्तहृदयो मूढधीरयम् अतृप्तस्ताननुध्यायन् मृतोऽन्धं विशते तमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे सप्तदशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।